ओम श्रीमन्महागणाधिपतये नमो नमः। नानाविध परिमलपत्र पुष्प अक्षतान् समर्पयामि। धूपाग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीमन्महागणाधिपतये नमो नमः। धूपमाघ्रापयामि, प्रत्यक्षदीपं दर्शयामि। धूपदीपानन्तरे शुद्धाचमनीयं सन्दर्शयामि, नैवेद्यं निवेदयामि। श्रीमन्महागणाधिपतये नमो नमः। प्रोक्ष्य परिशिच्य पुण्डरीकाक्षाय नमः। श्रीमन्महागणाधिपतये नमो नमः। निवेदयामि ज्ञानोदानः समानाः। नीराजनं दर्शयामि। घृतवर्तिसहस्रैश्च कर्पूरशकलैस्तथा नीराजनं मया दत्तं गृहाण वरदो भव। श्रीमन्महागणाधिपतये नमो नमः। आनन्दनीराजनं दर्शयामि, शुद्ध आचमनीयं समर्पयामि, रक्षान् धारयामि। जय बोलो गजानन महाराज की जय। ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्रीमन्महागणाधिपतये नमो नमः। वेदोक्तदिव्यसुवर्णमन्त्रपुष्पं समर्पयामि। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। सर्वोपचारपूजाः समर्पयामि। छत्रमाच्छादयामि, चामरैर्वीजयामि, नृत्यं दर्शयामि, गीतमाश्रावयामि, आन्दोलिकानारोहयामि, शकटानारोहयामि, गजानारोहयामि, मूषकानारोहयामि। समस्तराजोपचार भक्त्युपचार पूजाः समर्पयामि। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतायात् सद्यो वन्दे गणाधिपं। मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिप यत्पूजितं मया देव परिपूर्णं तदस्तु ते। अनया ध्यानावाहनाद षोडशोपचार पूजया भगवान् सर्वात्मकः सर्वं श्री महागणाधिपतिः सुप्रीतः सुप्रसन्नो वरदो भवतु। परमेश्वरार्पणमस्तु। अथ गोपालकृष्णस्वामिनः ध्यानम्। Sairam everybody. Today is very auspicious day and tomorrow is also Sri Krishna Janmashtami. In the Sai Mandir, every year we are performing in this Janmashtami Sri Krishna Swami Panchamrita Abhishekam with the Panchasukta Vidhana chanting and Sri Krishna Swami Ashtottara Satanama Archana and Vishnu Sahasranama Archana we are doing, and after that Chula Utsav means Dola Rohana Utsavam also performing in this mandir, and Sri Krishna Swami with Tulasi Dadas Archana and Vishnu Sahasranama Archana is also performing. Welcome to everybody Sai Mandir. Now Mahaganapati Puja finished. Now Gopala Krishna Swami means Sri Krishna Paramatma ka birth samay is midnight. That's why 12 o'clock also the Chola also we are performing in this mandir. Please everybody participate. Who are here are very lucky. They are blessed from the Lord Sri Krishna Paramatma. Now please everybody with Dhyana Mudra, please pray to Lord Sri Krishna. Om mandam mandam madhuraninadairvenumaporayantam brundam brundavanapuvigavam charayantam charantam chando bhage shatamukhamukhadvamsinan danavanam हंतारंदं कथयरसने गोपकन्या भुजंगम ललाटफलके वक्षस्थले कौस्तुभं नासाग्रे नवमौक्तिकञ्चकलयं विणुजगन्कणम्
सर्वांगे हरिचंदनं च कलयं कंठे च मुक्तावलीं गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः य वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् मंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबिके देवी नारायणि नमोस्तुते गोपालकृष्णस्वामिने नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि शुद्ध आचमनीयं समर्पयामि औपचारिकस्नानं ॐ महेरणाय चक्षसे उषतीरिव मातरः आपो जन यथा जनः श्रीकृष्णस्वामिने नमः औपचारिकस्नानं समर्पयामि ततः पञ्चामृतस्नानम् ओम आप्यायस्व समेतते विश्वतः सोमवृष्ण्यं भवावायस्य अंदరికి చెప్పు for everybody opportunity is giving 3 spoons of milk please you can pour to Lord Sri Krishna Paramatma one by one కంగారు లేకుండా it's okay now they come here please everybody Shri Krishnaya Namaha Shri Krishnaya Namaha Om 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 तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतैयच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनाधिरोहति एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वबुधैर्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युध्मः शरद्धविः सप्तास्यासन् परिधयः
त्रिसप्त समिधः कृताः देवायज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन्नो पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यारुषयश्च ये तस्माद्यज्ञात् सर्वहुतः संहृतम् वृषदाज्यम् पशोगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्माद् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावोरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य यद्वैश्यः पद्भ्यागुंशोद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्राद् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् दित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते
तस्य धीराः परिजानन्ति योनिम् मरीचीनां व्रतमिच्छन्ति वेधसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तौ इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीम् हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीम् श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहो बह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीभीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽध बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यर्नुत मे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगुं सर्वभूतानां ताभिहो बह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य महिश्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम्
स्रजन्तु स्निग्धानि चिक्लीतवसमे गृहे निज देवीं मातरं श्रियं वासज मे कुले आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् दिव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीरेव देवता पद्मानने पद्म ऊरू पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्त्यश्वाजा विगोरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां महालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते सोमं बिबतु वृत्रः सोमं धनस्य सोमिने मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मारये पद्मदलायदाक्षी विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था पुलकटितटी पद्मपत्रायताक्षी गम्भीरा वर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती
श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशमुपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्थाम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं ताम्। Everybody say सर्वमङ्गला माङ्गल्ये माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बिके देवी नारायणी नमोऽस्तुते कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोप कुमाराय गोविंदाय नमो नमः। देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः। गोपालकृष्णस्वामिने नमो नमः। औपचारिकस्नानं पञ्चामृतस्नानं समर्पयामि। वस्त्रार्थम् अक्षतान् समर्पयामि। उपवीतार्थम् अक्षतान् परिकल्पयामि। श्रीगन्धान् धारयामि हरिद्राचूर्णं कुङ्कुमविलेपनं समर्पयामि। पुष्पैः पूजयामि अक्षतैः पूजयामि। सबके लिए एक एक फ्लावर दे दिए डॉक्टर गारू। Now going to chant Vishnu Sahasranama Moola Stotram. Going to chant. If anybody chant, please say loudly. Om Sri Gurubhyo Namaha Harihi Om. Om Kshirodanvat Pradeshe Suchimani Bilasat Saikate Moktikanam मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्देनः पुनीयादरिनडिन गदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्विजदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेजमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रं रं यदेतं त्रिभुवनपपुषं विष्णुमीशं नमामि। नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ राम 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 ॐ श्रीराम राम राम ॐ श्रीराम राम राम। उद्भवः क्षोभणो देवः ॐ उद्भवः क्षोभणो देवः ॐ उद्भवः क्षोभणो देवः ॐ विश्वस्मै नमः ॐ विश्वस्मै नमः ॐ विश्वस्मै नमः। ॐ विश्वं विष्णुर्वषट्कारो वषट्कारो भूतभव्यभवत्प्रभुः
भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्थानुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भक्ता प्रभवः प्रभुरेश्वरः स्वयम्भोः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिर्धनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरो ध्रुवः शाश्वतः कृष्णो दीर्घः प्रदर्दनः प्रभूतस्त्रिकगुब्धामपवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः पुरुषाकपिरमेयात्मा सर्वयोगविनिःसृतः सर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाज्वलिः अनिर्देश्य बभुः श्रीमानमेयात्मा महाधृधृत् महेश्वासो महीभर्ता श्रीनिवासस्तदाङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणस्यास्ता विश्रुतात्मा दुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः ग्रणीर्ग्रामणे श्रीमान् न्यायो नेता समीर्णः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वसृड्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः
त्रिसामा अमृतांशोद्भवोऽभान् शशबिन्दुस्तुरेश्वरः औषधं जगतस्येतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजितो इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलस्य तावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिर्लुब्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलस्य रभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताजनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधरः अनिर्विण्णस्थविष्टो भोर्धर्मयोगो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहरः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सदाङ्गतिः सर्वदर्शी निवृत्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुखोजः सुहृदः सुहृदो वीरबाहुर्विदारणः स्वापरस्वपशो व्यापी नैकात्मा नैककर्मकृतो वत्सलो वत्सलो वत्सीरत्नगर्भोधनेश्वरः धर्मगुद्धर्मगृद्धर्मेशदक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्त्यनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभुर्गुरुः उत्तरो गोपदुर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभुर्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमभो मृतभः सोमः पुरुजित्पुरुषत्तमः विनयोजः सत्यसन्धो दाशार्हः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधजयोऽन्तकः अजो महार्हः स्वाभावुजोचिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः यक्षो महाशृङ्गः कृतान्तकृतो महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो घानो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमालीहलायुधः आदित्यो ज्योतिराजत्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषक्
सन्न्यासकृच्छमस्यान्तो निष्ठा शान्तिः परायणम् शुभाङ्गस्यान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीनिवासः श्रीनिधिः श्रीविभावरः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गस्य दानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरणीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः काननेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य पुरुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुजामुनः भूतावासो वासुदेवः सर्वासु नरयो नरः दर्पः दर्पदो दृप्तो दर्थरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एकोनैकः स वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो पुरुषोद्युजिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्भुजोश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवर्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दोरत्ननाभः सुलोचनः अर्को वादशरः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतपवः सर्वज्ञः सर्वतोमुखः शत्रुजच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिञ्चो भजकृद्भजनाशनः अनुर्बृहत्कृशस्थूलो गुणभुर्निर्गुणो महान् अधृतस्वधुतस्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमजितादमः अपराजितः सर्वतः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः
अभिप्रायः प्रजारोहोरः प्रजकृत्प्रीतिवर्धनः विहाय सकदिज्योतिस्सुरुचिर्हुतभुग्विभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्णः सदा मनुषी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दादिगः शब्दसः शशिरः शर्वरीकरः क्षमिडाम्बरः विद्वत्तमो वेदभजः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्दो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भजापहः चतुरश्लोकभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारजनजोधाता पुष्पहासः प्रजागरः ऊर्ध्वकस्तत्पथाचारः प्राणदः पणवः पणः प्रमाणं प्राणनरजः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिकः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञयुह्यमन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टाख्यदीशः पापनाशनः शङ्खपुर्नन्दकी चक्रीशार्ङ्गसन्वागताधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति शार्ङ्गसन्वागताधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदेशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदेशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदेशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति भ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वर कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि साई नारायणायेति समर्पयामि गोपालकृष्णस्वामी देवताभ्यो नमो नमः नानाविधपरिमलपत्रपुष्पाक्षतान् समर्पयामि
जय गोपाल कृष्ण भगवान की, राधा माय की, सत्यभामा माय की। पुंडरीक वरद गोविंद गोविंद, ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద, పాద వరద గోవిందో హరి. మధురం వసనం మధురం వలితం మధురం చలితం మధురం రమితం మధురం మధురాధిపతి అఖిలం మధురం మధురాధిపతే అఖిలం మధురం రేణో మధురా రేణో మధురా పాని మధురా పాదౌ మధురా నిత్యం మధురం సత్యం మధురం మధురాధిపతే అఖిలం మధురం గీతం మధురం పీతం మధురం భూతం మధురం సూక్తం మధురం రూపం మధురం తిలకం మధురం మధురాధిపతే అఖిలం మధురం కరణం మధురం కరణం మధురం కరణం మధురం రమణం మధురం విమితం మధురం సమితం మధురం మధురాధిపతే అఖిలం మధురం అధిపతే అఖిలం మధురం ఊజా మధురా మాలా మధురా యమునా మధురా వీచి మధురా సలిలం మధురం కమలం మధురం మధురాధిపతే అఖిలం మధురం గోపా మధురా గో మధురా యాస్తిర్మధురా సృష్టిర్మధురా దళితం మధురం ఫలితం మధురం మధురాధిపతే అఖిలం మధురం మధురాధిపతే అఖిలం మధురం नैवेद्यं निवेदयामि ततः मङ्गलनीराजनं दर्शयामि। పాట పాడతారమ్మా ఎవరన్నా ఆయన పూజించారు మళ్ళీ గారు పాట పాడండి प्रभु
माया मानुष वेश लीलाधर देवा अंतर्यामी प्रभु परमेश्वर माया मानुष वेश लीलाधर माया मानुष वेश लीलाधर माया मानुष वेश लीलाधर माया मानुष वेश शुद्धाजमनीयं दर्शयामि ओम नमस्करोमि रक्षां धारयामि नमस्कार मंत्रपुष्पम् ओम राजाधिराजाय प्रसय्यसाये नमो वयं वै श्रवणाय कुर्महे तदेकाभागाय मह्यं कामेश्वरो वै श्रवणो ददातु वेराजाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं आरमेष्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायीशान् सार्वभौमः सार्वायुषः आन्धाता परार्धातु पृथिव्यै समुद्रपर्यन्ताया एकराडिति तदप्येष श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आवीक्षितस्य कामप्रियैर्विश्वे देवाः सभासत इति सहितं विष्णवे दुरुन्निर्वपति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति स्तोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रणघाय विद्महे तीक्ष्णदग्मुष्ट्वाय धीमहि तन्नो नारदगुंहः प्रचोदयात्।